नमो नमः मित्राणि। अद्य अहं बनीघट्टप्राणीसङ्ग्रहालयस्य आगता अस्मि। पश्यन्तु, एषः दीर्घजीवः जिराफः। वृत्तस्य अभावात् वाहनस्य सुखं विहाय पादाभ्यामेव इह आगतस्मि। स्वास्थ्यं च धनं च उभयं रक्षयामि, किं न? सः भल्लूकः पश्यतु किं करोति। एतत् किमस्ति भोः? पश्यन्तु मित्राणि, वयं मानवाः स्वयं विचित्रप्राणिनः सन्ति। परन्तु अद्य अहम् आगच्छामि अन्यविचित्रप्राणिनां पश्यनार्थी। पश्यतु किमस्ति, शृगालः। शृगालः अत्र तत्र धावन्ति। एते च चञ्चला हरिणः। ते इतस्ततः धावन्ति। पश्यतु, गजः खादति। भवान् खादतु भोः, अहं न खादामि। पश्यन्तु, सः व्याघ्रः, परन्तु जाले अस्ति। अत्र अपि व्याघ्रमस्ति, परन्तु नास्ति, जाले मध्ये कोऽपि नास्ति। पश्यतु, पक्षी। समीचीनं खगाः सन्ति। धन्यवादः।